शिखर पर शब्द सुनाए।
योगीन्द्रयं द्विजकुलतिलकं श्रियं ब्रह्मनिष्ठं दत्तात्रेयं स्मरन्तं जनैकनिरतं सच्चिदानन्दमग्नं सिद्धं रेवातटस्थं निजपररहितं नित्यमत्तावधूतं सन्तं नारेश्वरं निजकलिमलं पाण्डुरङ्गं नमामि। प्रातर्नमामि भगवन्तमनन्तमाद्यं सच्चित्सुखात्मकसियत्रिदयं ददानम् ऐश्वर्यवीर्यशालिभुजैर्रसान्तं तं देवमातृवरदं न ददात्त सर्वं सर्वात्मकं सकलवन्दितपादपीठं भक्तानुरूपरूपमनेकमेकं तं सदेकनिलयं निलयाधीनं तं वाद्यवाद्यरसनं रसनादिगम्पम् यस्मिन्निदग्नगरशेषमनुप्रवेशं वस्त्रे गुणा इव गुणाधिगमप्रमेयं वैरस्वमे प्रतिदिनं कौशोभमानं भूते श्मशानकुवरेकमदर्गलीलं मायापदिं पदिविहीननिरस्तमाय यं योगी भोगी जटिमुण्डिन आस्तुवन्ति येति वेद निवः खलु यत्र मूका ओहं सवेनु भगवन् प्रणतोऽस्मि रङ्गेण वीतं स्तोत्रं चतुर्सोपसमन्वितं व्यावडे प्राप्तरुच्याय तस्य सुखदं भवेत् योगिरा दत्तदीपं